वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवद्विश्वतोमुखम् अल्पाक्षरं संदिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञा मनीषिणः। तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। अथ तृतीयोऽध्यायः प्रथमः पादः। तथा तृतीयोऽध्यायः प्रथमः पादः। प्रत्ययः प्रत्ययः परश्च परश्च आद्युदात्तश्च आद्युदात्तश्च अनुदातौ सुप्पितौ उदात्तौ सुप्तौ गुप्तिष्किभ्यः सन् गुप्तिचिकिद्भ्यः सन् मान् बदधांशाभ्यो दीर्घश्चाभ्यासस्य मान् बददांशाभ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तकारिच्छायां वा धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनख्य च सुप आत्मनः क्य च काम्यच्च काम्यच्च पमानादाचारे अमानादाचारे अधिकरणाचेति वक्तव्यम्। करणाचेति वक्तव्यम्। कर्तुक्यं सलोपश्च गृह्यं सलोपश्च सर्वप्रातिपदिकेभ्यः क्विप्वा वक्तव्यः। सर्वप्रातिपद्येभ्यः क्विद्वा वक्तव्यः।
दृशादिभ्यो भुव्यच्वेर्लोपश्च हलः दृशादिभ्यो भुव्यच्युर्लोपश्च हलः लोगितादिडाद्व्यख्यश् लोहितादिडाज्यः कष्टाय क्रमणे कष्टाय क्रमणे कर्मणोर्मन्थतपोभ्यां वर्तिचरोः कर्मणोरोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने आश्पोष्मभ्याम् उद्वमने शब्दवैरकलहाभ्रकण्डमेघेभ्यः शब्दवैरकलहाब्रकम्बमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायाम् सुखाद्भ्यः कर्तृवेदनायां नमो वरिवश्चित्रनर्घ्यश् नमो वरिवश्चित्रज्ञः च उच्चभाण्डचीवराण्णिन् उच्चभाण्डचीवराङ्गीं मुण्डमिश्रश्लक्ष्णलवनव्रतवस्त्रलकलकृततोस्तेभ्यो निच मुण्डमिश्रश्लक्षणलवनव्रतवस्त्रहलकालकृततोस्तेभ्यो च धातोरेकाचो हलादे ह्रियासमविहारेयम् धातोरेकाचोहलादिः क्रियासमाबिहारेयं नित्यम् कौटिल्ये गतौ नित्यं कौटिल्ये गतौ लुपसदचरजपजपदगदशगृभ्यो भावगर्गायाम् उपसदचरजपजपदः दशग्रेभ्यो भवगर्हायाम् सत्यापपाशरूपवीणातोलशोकसेनालोमत्वशमर्मवर्णचूर्णचुरादिभ्यो णिच् सत्यापपाशरूपवीणातुलिश्लोकसेनालोमत्वाच वर्मवर्णचूर्णचूरादिभ्यो च वा भ्राशब्लाशभ्रमुक्रमु क्लमोतसी त्रुटिलशः वा भ्राश ब्लाश भ्रमुक्रमुक्लमुत्रसि त्रुटिलशः यशोनुपसर्गात् यशोनुपसर्गात् संयसश्च यशश्च ज्ञाजनोर्जा ज्ञाजनोर्ज विधिर्गुणः दीर्घुणः ओतशनी औतशनि ग्रहीज्या वै व्यधी वष्टि विचति वृच्छति पृच्छति वृज्यतीनाम् इति च ग्रहीज वै व्यधिवष्टि विच्छति वृश्चति पृच्छति पृज्जीनाम् ङीति च शमामष्टानाम् दीर्घश्यनि क्षमामष्टानां दीर्घश्यनि दिवादिगणेषु ये धातवः विशेषधातवः सन्ति तेषां रूपाणि एतैः सूत्रैः निर्माणं भवति अन्ये धातवः यथा अतुपदा धातवः उत्तुपदा ऋतुपदा इत्यादि ये धातवः सन्ति तेषां रूपाणि तु दृष्टवन्तः अत्र द्रष्टुं शक्यते केचित् धातवः सन्ति उदाहरणार्थं वाब्राशब्लाश एतत् सूत्रं पूर्वमेव दृष्टं कुत्र वादिगणे एव एतत् सूत्रं दृष्टं तत्पूर्वमपि दृष्टं तत्र वादिगणधातुः अपि धातवः अपि सन्ति उदादिगणधातुः अपि द्विवादिगणः धातवः त्रयः धातुः भ्रमु क्लमु त्रसि इति त्रयः धातवः सन्ति भ्रमो इति धातुः वादिगणे अपि अस्ति द्विवादिगणे अपि अस्ति किन्तु द्विवादिगणे किं भवति तत् ब्रह्मधातोः रूपं ब्रह्म इति धातुः शमादि अन्तर्गणे वर्तते अतः शमामष्टानां
दीर्घः शनि शनि प्रत्यये परे शन प्रत्ययः तु दिवादिगण धातुभ्यः एव भवति शनि प्रत्ययः कर्तरि सार्वधातुके दिवादिभ्यः शन अतः ब्रह्मधातोः रूपं राम राम्य राम्य प्लस ति भ्राम्यति भ्राम्यतः इति एकं रूपम् वा इति अत्र उक्तम् अस्ति अतः विकल्पेन शप् प्रत्ययः विकल्पेन शन प्रत्ययः शप् प्रत्ययः तु उत्सर्गः एव तदपि भवति अतः भ्रमति भ्रमतः भ्रमति इति रूपाणि रूपद्वयम् प्रकार रूपद्वयम् क्लमो अपि एषः धातुः अपि शमादि अन्तर्गणे वर्तते क्षमम् अष्टानां शनि इति सूत्रेण दीर्घः भवति तेन किं भवति क्लां भवति किन्तु अत्र वा इति अस्ति विकल्पेन षन् प्रत्ययः भवति इत्युक्ते अन्य शप् अपि भवति शप् योजयित्वा क्लां भवति वा भवति कथं भवति तत्तु स्टिवु क्लमु शमाम् इति सूत्रमस्ति किल तद्दृष्टं पूर्वं स्टिवु क्लमु इति सूत्रमस्ति किल तेन अत्र अस्ति उदाहरणं पश्यतु अत्र कुत्र अस्ति द्रष्टुं शक्यते क्लमु स्टिवु क्लमु चमांशिति इति सूत्रे षित् प्रत्यये परे क्लमु यद्यपि शमादि अन्तर्गणे वर्तते शमामष्टानां शनि इति सूत्रेण न तु दीर्घत्वं किन्तु स्टिवु क्लमु चमांशिति इति सूत्रेण 7374 अस्ति शमामष्टानां शनि एतेन सूत्रेण दीर्घत्वं भवति शित्ति प्रत्यये परे इत्युक्ते शप् प्रत्यये परे शन प्रत्ययः अपि षित् प्रत्ययः अतः क्लाम्यति अथवा क्लामति इति रूपद्वयम् किल आं वा ह्यः दृष्टम् अस्माभिः त्रस् अपि अन्य धातुः अस्ति दिवादिगणे एव त्रस् धातोः अपि विकल्पेन शन भवति इत्युक्ते शन प्रत्ययं योजयित्वा एकं रूपं शप् प्रत्ययं योजयित्वा अन्यरूपं त्रस्येति त्रसति इति यद्यपि एतत् सूत्रं भाभ्राशब्लाश पूर्वं दृष्टं तथापि अत्र पुनः एकवारं मया अत्र उक्तमस्ति तत्र कृपया पश्यतु द्विवादिगण धातोः रूपाणि एव अस्यां सञ्चिकायाम् अस्ति रूपाणि सन्ति सूत्रेषु उक्तेषु धातुषु निम्नलिखिताः धातवः दिवादिगणे अन्तर्भवति ये धातवः अत्र उक्तानि सन्ति तेषु त्रयः धातवः दिवादिगणे सन्ति ते के ब्रह्म क्लं त्रस् भाभ्राशब्लाश एतत् सर्वं दृष्टम् अस्माभिः पूर्वं दृष्टं कर्तरि सार्वधातुके एतेषां धातुभ्यः षन् प्रत्ययः विकल्पेन भवति इति सूत्रम् अतः तत्र ब्रह्मो अनवस्थाने अस्ति ब्रह्मो अनवस्थाने इति धातुः दिवादिगणे वर्तते ब्रह्मोच्चारणे द्वादिगणे ब्रह्मो अनवस्थाने इति दिवादिगण धातुः क्लमो ग्लानौ तदपि दिवादिगण त्रसि उद्वेगे अपि तदपि अतः एतेषां धातूनां रूपाणि सूत्रद्वारा पश्यामः प्रत्यय शन used the कर्तरि after the dhatus brahm धातु क्लम धातु and tras धातु ब्रह्म भ्रमति रूपं पश्यतु ब्रह्मो इति उदित् धातुः द्वित्वात् निष्ठा प्रत्यये इतः निषेधः भवति भवतु ब्रह्म प्लस् तेप् भ्रमति इति एकं रूपं परं प्लस् शन
प्लस भ्राम्यति इति द्वितीयरूपम्। अतः भ्रमति भ्राम्यति इति। तद्वत् क्लम् धातुः क्लमु शप् प्रत्ययं योजयित्वा दीर्घत्वं भवति वा शममष्टानां शनि इति सूत्रेण न, किन्तु स्टिव् क्लमुचमां शिति इति सूत्रेण शिति प्रत्ययपरे दीर्घत्वं भवति एव, अतः क्लामति। एतेन सूत्रेण एव शन् प्रत्ययमपि योजयित्वा क्लाम्यति इति रूपम्, अतः क्लामति क्लाम्यति इति रूपम्। त्रस् धातुः अस्ति उद्वेहे अर्थे, तत्रापि रूपद्वयं त्रसति त्रस्यति। कर्तरि सार्वधातुके शप् विकल्पेन शन् दिवादिभ्यः वा भ्राश भ्राश इति दिवादिभ्यः शन् तेन त्रस्यति इति रूपद्वयम् किल। अनन्तरम् अतः त्रयः धातवः विशेषधातवः। अत्र द्वितीयसूत्रं यशोऽनुपसर्गात्, एतदपि दृष्टम्। अनुपसर्गात् यस् धातोः शन् प्रत्ययः विकल्पेन भवति इति उक्तम्। एतदपि आल्रेडि कवर्ड्, पूर्वम् उक्तमेव। कर्तरि सार्वधातुके शप् यशोऽनुपसर्गात् वा दिवादिभ्यः वा शन्। कर्तरि सार्वधातुके प्रत्यये परे अनुपसर्गात् यस् धातुः शन् प्रत्यय विकल्पेन भवति, अतः अनुपसर्गात् इति अत्र उक्तम् अस्ति। अतः उपसर्ग यदि उपसर्गेण भवति तर्हि शप् न भवति, किन्तु शन् एव भवति। दिवादिभ्यः शन् इति सूत्रेण शन् एव भवति, न तु शप्। अत्र उपसर्गं विना अनुपसर्गिकधातोः विकल्पेन शन्, अतः शप् अपि भवति। शप् योजयित्वा धातोः रूपं लट्लकाररूपम्, उदाहरणार्थं यसति यस्तः यसन्ति, अथवा यस्यति यस्यतः यस्यन्ति इति शन् प्रत्ययं योजयित्वा रूपाणि एतदपि दृष्टम्। अन्यत् तृतीयसूत्रमस्ति संयसश्च। मया उक्तं गतवर्गे, किमुक्तम्? एतत् सूत्रं नियमनसूत्रम् इति। कथं नियमनं करोति, नियमयति इति पृच्छेत्। दिवादिभ्यः शन् इति सूत्रमस्ति, भवतु। दिवादिभ्यः धातुभ्यः शन् प्रत्ययः शन् प्रत्ययः भवति। वा भ्राश ब्लाश इति सूत्रेण विकल्पेन शन् प्रत्ययः भवति एतेभ्यः धातुभ्यः। यशोऽनुपसर्गात् इति अत्र यस् धातुः तु दिवादिगणे एव वर्तते, अतः दिवादिभ्यः शन् इति सूत्रेण यस् धातोः शन् प्रत्ययः भवति। अत्र अनुपसर्गात् इति उक्तम् अस्ति, अतः यस् धातोः केवलं यस् धातोः दिवादिभ्यः शन् भवति। यदि सन् उपसर्गः भवति तर्हि सम् उपसर्गे भवति। सन् उपसर्गे सम् उपसर्गिकधातोः शन् भवति इति नियम्य इति नियमनं कृतमस्ति। यस् धातोः दिवादिभ्यः शन् इति सूत्रेण शन् प्रत्ययः भवति। शन् प्रत्ययः विकल्पेन भवति। शन् प्रत्यय विकल्पेन इत्युक्ते शप् अपि भवति इत्यर्थः, अतः एव रूपद्वयम्। संयसश्च इति उक्त्वा सम् उपसर्गिक यस् धातोः अपि तं पूर्वक यस् धातोः शन् प्रत्ययः विकल्पेन भवति इति अत्र नियमनं कृतम् अस्ति, अतः एव नियमनसूत्रम्।
यस् धातोः विकल्प अनुपसर्गिक यस् धातोः शन प्रत्यय विकल्पेन भवति उपसर्गिक सम उपसर्गिक यस् धातोः एव उपसर्ग सम उपसर्गिक धातोः एव शन प्रत्ययः विकल्पेन भवति यदि कोऽपि अन्यः उपसर्गः भवति तर्हि तर्हि शन प्रत्ययः विकल्पेन न भवति किं भवति विकल्पेन न भवति इत्युक्ते विकल्पेन न भवति नित्यं भवति इत्यर्थः अतः एतत् नियमनसूत्रम् एव अतः एव काशिकायां तत्र उक्तम् आरम्भः सिद्धे सति आरम्भः नियमार्थः अत्र पश्यतु यशोनुपसर्गात् इति सूत्रेण षन् प्रत्ययः विकल्प्यते एतेन अपि षन् प्रत्ययः विकल्प्यते एव अतः नियमनं करोति नियमनम् एव कथम् अतिदेशः भवति मया उक्तं गतवर्गे एतत् चिन्तनीयमिति चिन्तयित्वा वदामि यशोनुपसर्गात् इति सूत्रेण षन् प्रत्ययः विकल्प्यते सन् इति यत् उक्तम् अत्र यत् विकल्प्यते तदेव अत्रापि किन्तु उपसर्गिक सम् उपसर्गिक यस् धातोः विकल्प्यते इति अत्र नियमनं करोति एतत् सूत्रं नियमनं करोति अन्ये उपसर्गाः यदि अन्य उपसर्ग यदि भिन्न संभिन्नाः उपसर्गाः भवन्ति चेत् तत्र षन् प्रत्ययः विकल्पेन न भवति इत्यर्थः अतः एव नियमनम् आगम्यते यशोनुपसर्गात् having stated yasopanasarsgat shan pratyaya is ordained optionally. Again, the next sutra says sahi yasascha with some upasarga yes dhatu will take vikalpena shan. It means niyamanam means what has already been stated. Again, it is stated for a particular thing. Then it is niyamanam. Particular condition is that. Means instead of some, if any other upasarga is pra or a, etc., then shan pratyaya will not be optional. That is the meaning. Therefore, it is niyamanam. Follow. Yes. Do you hear me? Yes. Do you follow what I said? Yes. Right. For some upasarga, shyam is not optional, is it? Sorry? For when some is applied to yes, the Shan is optional. Shyam is optional. Yes. Yaso yasah nupasargat. Yaso nupasargat iti shan विकल्प्यते यशोनुपसर्गात् इति सूत्रेण यः शन् प्रत्ययः विकल्प्यते सः सम् उपसर्गिक यस् धातोः भवति इति पुनः उक्तत्वात् एतत् सूत्रं
अथवा उक्त्वा पुनः उक्त्वा एतत् सूत्रं सम् उपसर्गिक यस् धातोः विषये शन विकल्पः शन विकल्पस्य नियमनं करोति. Please try to understand what I wrote in Sanskrit, what I told now in English. These are my words. There you said dhatohu, but it's written dhatuhu. Right. Pasargika, I'll change it. yes. यशोनुपसर्गात् इति सूत्रेण यशोनुपसर्गात् इति सूत्रेण यशोनुपसर्गात् कुत्र अस्ति सूत्रं 3170. यशोनुपसर्गात् इति 3170 इति सूत्रेण यः श्यन् विकल्प्यते सः सः इत्युक्ते सः श्यन् प्रत्ययः सः श्यन् सः इत्युक्ते सः श्यन् प्रत्ययः सः श्यन् समुपसि यस् धातोः भवति इति पुनः उक्तम् अस्ति. अतः एतत् सूत्रं सम् उपसर्गिक यस् धातोः विषये षण् प्रत्ययस्य विधानं विकल्पविधानं षण् प्रत्ययस्य विकल्पविधानस्य नियमनं करोति. These are my sentence. So dhatu, the previous sutra, where shan is optionally ordained for yes dhatu. Now it is limited to the yes dhatu having upasarga some. It means when other upasargas are there, it will not, shan is not vikalpa. That is why it is called niyamanam. Got it? Yes. Okay. Yesterday I was thinking, I was got a little confused. But they will not said in detail. They will not discuss. They will say just Arambaha iti Kashikaya Muktamasti. So anyway, I will return this point. Okay. अतः सम् उपसर्गिक धातोः रूपद्वयम् अस्ति. So अत्र अस्ति. Oh, okay. I should put it here, not there. So I'll cut this. This is not Niyamana Sutra. Wrong place. This is Sonapasarga. It should come here. Sutra. Sanyasascha. And this is this sutra, Niyamana Sutra. So Vidhi I will remove Niyamana Sutra. अतः समुपसर्गिक यस् धातोः विकल्पेन शन् योजयित्वा संयसति इति रूपम् अथवा संयसति इति रूपम् इति ओके भवतु. इदानीम् अग्रिमसूत्रम् ज्ञा जनोर्जा. एतदपि दृष्टम्. ज्ञा इति कर्यादिगणधातुः, जन् जीवादिगणधातुः, शितिप्रत्ययपरे जा आदेशः ज्ञा जनोर्जा. कुत्र अस्ति? सप्तम अध्यायस्य तृतीयपादे एकोन-अशीतितम सूत्रम्. ज्ञा जनोर्जा. शितिप्रत्यये परे ज्ञा धातोः स्थाने जन् धातोः अपि स्थाने जा इति
अत्र विभक्तिप्रत्ययः नास्ति, लुप्तविभक्तिकम् इति कथ्यते। सूत्रेषु एतावत् भवति, विभक्तिप्रत्ययः लुप्तः, लोपः भवति। पाणिनिमहर्षिणा कर्तुं शक्यते, अस्माभिः न। किन्तु पाणिनिमहर्षिणा वक्तुं शक्यते। ज्ञाधनुजा इति सूत्र सूत्रार्थम् एतावत् वक्तुं शक्यते। लुप्तविभक्तिकं जा इति आदेशः। कदा भवति जा आदेशः? शिति प्रत्यये परे। कुत्र अस्ति एतत् सूत्रम्? अङ्गस्य अधिकारे। अङ्गस्य अधिकारसूत्रं तस्मादारभ्य षष्ठाध्यायस्य पादतः आरभ्य सप्तमाध्यायस्य अन्तिम पादस्य इत्युक्ते चतुर्थपादस्य अन्तिमसूत्रपर्यन्तं पञ्च पादाः सन्ति किल। अङ्गस्य अङ्गस्य इति अधिकारसूत्रं पञ्चसु पञ्चसु पादेषु अधिकारसूत्रस्य प्रसक्तिः अस्ति। एतत् सूत्रं कुत्र अस्ति? तृतीय अध्याये। अतः अङ्गस्य ज्ञाधातोः जन् धातोः शिति प्रत्यये परे। अत्र पश्यतु, जन् इति धातुः कुत्र अस्ति? जन् इति धातुः यद्यपि जन् धातुः अस्ति, उदाहरणार्थं जुगोत्यादिगणे अपि जन् धातुः अस्ति, तत्रापि जनने इति अर्थे जुगोत्यादि थर्ड कांजुगेशन तत्रापि जन् अस्ति। अतः एव उक्तम् अतः जनेः दैवादिकस्य इत्युक्ते किं? दैवादिकस्य दिवादिगणस्य धातोः ग्रहणं भवति, न तु जुहोत्यादि। अवगम्यते? न तु जुहोत्यादि धातुः। जुहोत्यादि न तु जुहोत्यादिगणे अपि जन् धातुः अस्ति। जनने इति अर्थे जन् धातुः अस्ति जुहोत्यादिगणे। तत्र रूपं भवति जजन्ति, जजातः, जज्ञति इति रूपम्। जुहोत्यादिगणे जन् धातोः रूपं जजन्ति, जजातः, जज्ञति। उदाहरणार्थम् अत्र पश्यतु, जजन्ति, जजातः, जज्ञन्ति इति रूपम् अस्ति तत्र। अत्र जन् इति सूत्रे उक्तं कस्य गणस्य धातुः? दिवादिगणस्य। तदर्थमेव अत्र काशिकाकारेण उक्तं जनेः दैवादि तस्य ग्रहणं। दैवादिकस्य इत्युक्ते दैव इति युक्ते न तु देवः, न तु इन्द्रः, वायुः, देव, शिव। दिवादिगणस्य, दिवादि शब्दस्य तद्दितरूपं, तद्दितान्तरूपं दैवादिकस्य। काशिकावृत्तिः। काशिकाकारः वदति जन् धातुः दिवादिगणस्य धातुः, न तु जुगोत्यादि। दिवादिगणस्य धातुः इति उक्तम् अस्ति, अतः न तु जुगोत्यादि। या इस् आदेश फॉर ज्ञा धातु कुत्र अस्ति? त्रयादिगणे, नवमगणे। जन् धातु कुत्र अस्ति? दिवादिगणे। या इस् आदेश इन द प्लेस ऑफ ज्ञा एंड जन् व्हेन? कदा? चिति प्रत्यये परे। अतः जनी प्रादुर्भावे इन द सेंस ऑफ गिविंग बर्थ, प्रादुर्भावे जननम। जन् धातोः स्थाने ज्ञा आदेशः भवति। कदा भवति? चिति प्रत्यये परे। अत्र कर्तरि सार्वधातुके दिवादिभ्यः शन् एव भवति, तेन शिति प्रत्यये जन् धातोः स्थाने ज आदेशं कृत्वा जाय आत्मनेपदी धातुः, अतः जायते टित आत्मनेपदानां टेर इति। ता इति ताञ्ज इति धातुः प्रत्ययः किल। ता आताञ्ज ता सातान्तं विट्वगि मगिङ् इति धातुः।
आत्मनेपदरूपं लट्लकारविषये ते इते अन्ते से इते द्वे ये मघे किल एवघे मघे अतः टित आत्मनेपदानां तेरे लट्लकारे ते भवति मूलप्रत्ययाः सन्ति ता ताञ्ज ता ता ताञ्ज मूलप्रत्ययाः लट्लकारविषये किं भवति ते इते अन्ते स्ते इते द्वे ये मघे मघे इति रूपम् अतः जाय प्लस ते जायते जायते जायेत जायेते जायन्ते इति रूपम् लङ् रूपं किं वदतु मध्यमपुरुष बहुवचनं लङ् रूपं जन्धातोः हम्म, उत्तम पुरुष बहुवचनं मध्यमपुरुष टु मध्यम मध्यमपुरुष ब- बहुवचनं अजायध्वम् अजायध्वं सम्यक् उक्तम् अजायध्वम् अट्टगम भवति तेन अजायध्वम् तद्वदेव अन्यानि रूपाणि अन्य लकाररूपाणि लट् लङ् लोट् लिङ् अनन्तरं So निदेर्गुणः the meaning of this the two dots will be different, but the form is the same. न तु फार्म् कथं समानं भवति ज्ञा इति धातु कुत्र अस्ति त्रयादिगणे त्रयादिगणे धातुः ज्ञा धातुः अस्ति तत्र श्ना प्रत्ययः भवति न तु श्यन् कथं समानं भवति रूपं किल Okay. तत्र ज्ञा धातुः अस्ति तस्य स्थाने क्षिति प्रत्यये परे जा भवति जा प्लस शकारः इत्वर्णः जाना जानाति जानीतः जानन्ति भिन्नरूपाणि एव किल प्रत्ययः भिन्नः अतः रूपाणि अपि भिन्नानि एव भवतु अनन्तरं मिदेर्गुणः मिद् इति धातुः कुत्र अस्ति दिवादिगणे एव अस्ति तत्र मिद् धातोः विशेष एतेन विशेषसूत्रेण मिद् धातोः विषये एव भवति किं भवति गुणः भवति यद्यपि धातुः दिवादिगणधातुः दिवादिगणधातूनाम् अङ्गकार्यं गणविकरणप्रत्यय कृते यदि गणविकरणप्रत्ययः परः भवति धातोः अङ्गकार्यं न भवति कथं न भवति किमर्थं न भवति शन् इति सार्वधातुक अपित् प्रत्ययः अतः अङ्गकार्यस्य निषेधः भवति अङ्गकार्यं घनविकरण घनविकरण प्रत्ययस्य घनविकरण प्रत्यय दृष्ट्या प्रत्यय कृते अङ्गकार्यं निषेधः भवति प्रत्ययः तु शन् अपित्वात् सार्वधातुकप्रत्ययः एव तिंशित् सार्वधातुकं किन्तु अपित् अपित्वात् ङित्वत् भवति कथम् अङ्गकार्यं भवति अङ्गकार्यस्य निषेधः एव भवति किन्तु विद्धातोः अङ्गकार्यं भवति एव मिदेर्गुणः इति सूत्रेण शितिप्रत्यये परे अङ्गकार्यं भवति चित्प्रत्ययः सार्वधातुकप्रत्ययः सार्वधातुक शित् इति सार्वधातुक एव सार्वधातुक शित् प्रत्यये परे शित् प्रत्यये परे विद्धातोः गुणः भवति गुणः आदेशः कुत्र भवति विद् इति गुणः तु अकार एकार ओकार गुणः कस्मिन् स्थाने भवति इको गुणवृत्ति इति परिभाषया इकः स्थाने एव भवति मिद् इति धातुः अस्ति मिद् मकारः इकारः अनन्तरं दकारः मिदेः गुणः मिद् धातोः गुणः आदेशः भवति इति सूत्रेण उक्तं गुणादेशः कुत्र भवति इको गुणवृत्ति इति सूत्रेण इकः स्थाने अत्र इक् वर्णः कः इकारः तस्य स्थाने एव गुणादेशः भवति गुणादेशं कृत्वा मेद् गुणादेशं कृत्वा मेद्
अनन्तरं षित् कदा भवति शिति प्रत्यय शित् प्रत्ययः अस्ति एव परः शन् मेद् प्लस् य परस्मैपदी धातु अतः तिप् प्रत्ययः मेद्यति मेद्यतः मेद्यन्ति इति रूपम् न तु मिदति मेद्यति निदेः गुणः भवति मेद्यति मेद्यतः मेद्यन्ति अमेद्यत अमेद्यताम् अमेद्यन् मेद्यतो मेद्यताम् मेद्यन्तो मेद्येत् मेद्येताम् मेद्येयुः इति सार्वधातुकलकाररूपाणि मिदेः इति षष्ठी विभक्तिः गुणः आदेशः चिति सप्तमी एकवचनं तस्मिन् इति निर्दिष्टे पूर्वसिति परिभाषया मिदेः स्थाने गुणादेशः भवति तत्रापि मिदेः इति इत्यः स्थाने एव किल तेन कृतिः निदेः अङ्गस्य एकः गुणः भवति शिति प्रत्यये परे इकार of mid धातु replaced by guna letter when shit pratyaya follows निमिदा निमिदा इति औपदेशिकरूपं तत्र आदिः ङीटुडः सूत्रेण ङी इत्वर्णः उपदेशे अजनासिक इति सूत्रेण अपि इत्वर्णः अतः धातोः रूपं मिद्येव स्नेहने इति अर्थे प्रयुज्यते दिवादिगण क्षम्यताम् आत्मनेपदी धातुः न तु आत्मनेपदी धातुः कथम् आत्मनेपदी परस्मैपदी मया सम्यक् एव परस्मैपदी एव न तु आत्मनेपदी क्षम्यताम् यद्यपि आत्मनेपदी अत्र लिखितं परस्मैपदी धातुः एव मेद्यति इति रूपं न तु मेद्यते मेद्यति मेदितः मेद्यति इति रूपम् इदेर्गुणः अनन्तरं किमस्ति अतः वाभ्राश ब्लाश भ्रमो क्रमो त्रसि त्रुटिरशः यशोनुपसर्गा संयसश्च ज्ञाजनोर्च मिदेर्गुणः कति धातवः दृष्टवन्तः विशेषधातवः भ्रमो क्रमो त्रसि इति त्रयः यशः यस् धातु जन् धातु मिद् धातु षड् विशेष धातवः दृष्टाः अत्र पश्यतु अत्र अस्माकम् आवली अस्ति अत्र ब्रह्मो धातोः भ्राम्यति भ्रमति क्लमु धातोः क्लाम्यति क्लामति त्रसि धातोः रूपं त्रस्यति त्रसति यसु यस् धातोः यस्यति यसति यं सम्पूर्वक यस् धातोः संयस्यति संयसति जनि प्रादुर्भावे जायते निमिदा दृष्टं वेद्यति अवगम्यते एतत् पर्यन्तम् Yes. इदानीं दो शो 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 अत्र पश्यतु किञ्चित् समानम् अस्ति एतेषां चतुर्णां धातूनां मध्ये किञ्चित् समान विषयमस्ति किं तत् something is common among these four between these four what is that The yeah. no सर्वे ओकारान्त धातवः ओ तत्र दो एव धातुः न तु ओ इति वर्णः दो इति धातुः दो शो शो इति ओकारान्त धातु दो अवखण्डने शो तनुकरणे शो छेदने शो अंतःकर्मणि ओत्तः शनि ओतः शनि इति सूत्रेण तदेव अग्रिमसूत्रम् ओतः शनि 7371 ओतः शनि किं भवति ओतः शनि ओतः इत्युक्ते ओकारान्त धातूनां शनि प्रत्यये शन् शनिति Lopa.
उकारस्य लोपः कदा शन् प्रत्यये शन् प्रत्ययः केभ्यः धातुभ्यः भवन्ति शन् भवति दिवादिगण धातुभ्यः एव शन् प्रत्ययः भवति अतः ओतः इत्युक्ते लोपः ओतः ओतः धातुः ओतः धा धातुः धातुः इत्युक्ते कस्मिन् गणे वर्तते दिवादिगणे एव किल ओतः शनि अत्र उक्तं शन् प्रत्यये परे कस्मात् धातोः शन् प्रत्ययः भवति दिवादिगण धातोः परः एव शन् प्रत्ययः भवति अतः एते ओकारान्त धातोः कस्मिन् गणे वर्तन्ते दिवादिगणे एव divided. you follow shan pratyaya is given shan pratyaya is ordained only for the dhatus of the fourth conjugation therefore okaranta is dhatus when you say those dhatus must be belonging to divadigana only right Ah, ओकारान्तस्य अङ्गस्य शनि परतः किं भवति लोपः भवति तेन पश्यतु शो धातु छो धातु द्यो धातु दो धातु कुत्र अस्ति हा? दो अवकण्डने अस्ति कुत्र अस्ति शो छो शो अस्ति हा, पश्यतु शो धातु दिवादिगण धातुः शो धातुः न तु द्यो अवद्यति तु द्यति अवद्यति अवपूर्वक द्य धातुः एतत् न भवति दो द्यति दो एव दो यति भवति अवपूर्वक धातु भवतु दो न तु शो यो दो एव शो धातुः क्षम्यताम् शो प्लस् टिप् कर्तरि सार्वधातुके दिवाद्येभ्यः शन् इति सूत्रेण शन् भवति शन् प्रत्ययं योजयित्वा शो शन् प्रत्यय कृते शन् प्रत्ययस्य कृते शो अङ्गं भवति अङ्गस्य अन्त्यवर्णः ओकारः अतः ओकारान्त धातोः ओतशनि सूत्रेण ओकारस्य लोपः भवति लोपं कृत्वा शकार एव भवति श्यति इति रूपं श्यति श्यतः श्यन्ति श्यसि श्यतः श्यत श्यामि श्यावः श्यामः तद्वदेव अश्यत् अश्यताम् अश्यन् श्यतु श्यतां श्यन्तु श्येत् श्येतां श्येतां श्येयुः ये रूप दो अवकण्डने दो प्लस शन प्लस टिप ओकारस्य लोपं कृत्वा द्यति अव उपसर्गिक यति धातोः रूपम् अवद्यति अवद्यतः अवद्यन्ति अवद्यसि अवद्यतः अवद्यत अवद्यामि अवद्यावः यामः तद्वत् शो धातुः शो धातोः अर्थः कः शो अन्तःकर्मणि टु किल् डिस्ट्राय् शो तत्र किं भवति शो आदिवर्णः कः मूर्धन्य शकारः धात्वादेः शः सः इति सूत्रेण सकारादेश भवति धात्वादेः शः सः सूत्रस्य का संख्या नंबर व्हाट्स द नंबर 61 60 So 61 60 664. 64 yes so therefore सकारादेशं कृत्वा सो अनन्तरम् ओतश्यनि सूत्रेण ओकारस्य लोपः तेन स्यति इति रूपं स्यति स्यतः स्यन्ति स्यसि स्यतः स्यत स्यामि स्यावः स्यामः तद्वत् चो धातोः रूपम् अपि तत्र किं भवति ओकार लोपः ओकारलोपं कृत्वा च्यति च्यतः च्यन्ति इति रूपम् एतावत्
चतुर्णां धातूनां रूपं भवति ओतश्यनि इति सूत्रेण। अवगम्यते? यस् आर् नो? Yes. अनन्तरं ग्रहीज्याब् यदि वष्टि विचति वृश्चति पृच्छति भ्रजतीनाम् इति च। एतत् सूत्रं स्मर्यते वा? किम् उक्तम्? एतत् सूत्रं स्मर्यते किम्? This is in the Samprasaranam एक्साक्ट्लि। context. एते वदतु संस्कृते। Ete Samprasarane हम्म, Asti. सम्प्रसारणधातवः। सिम्पल्। Yeah, Samprasarana Datava. एते सम्प्रसारण धातवः। 6115 अपि House. Yes. 6116 अपि वचिस्वपि यजादीनां चिति 6150 पूर्वसूत्रम्। ग्रहीज्या वै वेदि वष्टि विचति वृश्चति पृच्छति भ्रजति राम् इति च। एतदपि ये धातवः अत्र सन्ति ते सर्वे सम्प्रसारण धातवः। अत्र एतद् वदतु वचस्पति। कति धातवः सन्ति अत्र 6116 सूत्रे? कति? Nava. नवधातवः सन्ति। Nava Datava एतद् वदतु, Santi. एते सर्वे धातवः दिवादिगणे सन्ति वा? No. न। रग् धातुः ग्रहि धातुः क्रयादिगणे वर्तते। ज्या धातुः अपि क्रयादिगणे वर्तते। पेञ् धातुः भुवादिगणे वर्तते। केवलं व्यदि धातुः एव दिवादिगणे वर्तते। अन्ये धातवः अन्येषु गणेषु वर्तन्ते यदि एव दिवादिगण धातवः। इदानीं वदतु व्यदि धातोः रूपं। यदि परस्मैपदी धातुः अस्ति। भवान् वदतु यदि यद् धातु तिप् प्रत्ययं योजयित्वा अनन्तरं किं भवति? Vyadyati. यद् अनन्तरं किं भवतु? यद्यति भवान् एव उक्तवान् सम्प्रसारण धातुः। सम्प्रसारणं Oh. न कृत्वा एव यद्यति कथं रूपं वदति? कथं? कर्तरि सार्वधातुके दिवादिभ्यः शन् भवति किल? Ah. शन् इति सार्वधातुक प्रत्ययः सार्वधातुक अपि तपित्वात् ङित्। अतः ङिति च ङिति प्रत्यये परे। अत्र ङित्वम् अस्ति वा नास्ति? प्रत्ययस्य Asti. ङित्वम् अस्ति। सार्वधातुकम् अपित् ङित्वत् भवति। अतः ङित् प्रत्यये परे सम्प्रसारण धातोः किं भवति? सम्प्रसारणं भवति। क्रियतां सम्प्रसारणं क्रियताम्। वदतु सम्प्रसारणरूपं किं धातोः? अत्र के वर्णाः सन्ति? वकारः, यकारः, Yakar. अकारः, तकारः। अत्र चत्वारि वर्णानि सन्ति। कस्मिन् स्थाने कस्य आदेशः भवति वदतु? सम्प्रसारणम् इत्युक्ते किम्? इक् सम्प्रसारणम्। वदतु वचस्पति। कस्मिन् स्थाने कस्य आदेशः भवति? But here we have two तो what? candidates.
Why not 2? Why we have 100? That is no problem. Shiti pratyaye pare, when shit pratyaya follows. So you have to see from the right to left. What is the last letter? Mm. Shiti, takara. Takaraha, ikvarnaha va, yan varnaha va, na. Akaraha, na. What is samprasaranam? Ik yanaha samprasaranam. Ik yanaha is yanaha stane ik adeshaha samprasaranam. Samprasaranam is that which is the replacement of ik letter, replacement of n letter by the ik letter. N is there, stani, ik will be the adesha. What are the n letters here? Yakara, n letter, Yeah. Yes. Akara, n letter, and you have to see what is the condition. Shiti pratyaye pare, due to the following one. Therefore, you cannot go here. Immediate letter is Yakara from the standpoint of Shen, right? Shen Yes. pratyase krite कः यन् वर्णः यकार यकारस्य स्थाने सम्प्रसारणादेशः भवति कः आदेशः सम्प्रसारणादेशं कृत्वा यकारस्य स्थाने आदेशः वाट् Ikar bhavati. इकारः इकारस्य यकारस्य स्थाने इकारादेशः सम्प्रसारणं replacement of n by ik is सम्प्रसारणं and the process and ikarasya api samprasarana sanya asti kila that Mhm. ik letter which replaces the n that also enjoys samprasarana sanya. Therefore now when a samprasaranam follows the n there will not be samprasaranam. Akara will not undergo samprasaranam. Na samprasarane samprasaranam we have seen, right? Now Yes. this ikarasya samprasarana sanya asti samprasaranat iti sutrena e plus a samprasaranaत् अचः अचवर्णः अस्ति तेन किं भवति पूर्वपरयोगस्थाने पूर्वः सम्प्रसारणम् आदेशः भवति तेन e plus a is e. Don't do n sandhi again, otherwise back to same thing. Mhm. तेन रूपं किं न वदतु न तो व्यद्यति Vidyati. विद्यति पियर्स् विद्यति भवान् वदतु लट् रूपं लङ् लोट् अण्ड् लिङ् Vidyati, vidyatah, vidyanti, vidyasi, vidyatah, vidyatha, vidyami, vidyavah, vidyamah. Avidyat, avidyatam, avidyan, avidyah, avidyatam, avidyata, avidyam, avidyava, avidyama. अविध्यम् अविद्याव अविद्याम महाप्राण तथा विद्यम विद्ध Vidyatu, vidyatam, vidyantu, vidya, vidyatam, vidyata, vidyani, vidyava, vidyama. Vidyet, vidyetam, vidyeyoh, vidyehe, vidyetam, vidyeta, vidyeyam, vidyeva, vidyema. अतः अत्र यद् व्यदि व्यद् धातुः एव दिवादिगण धातुः वष्टि इति एते धातुः अन्यगणे अन्येषु गणेषु अत्र नास्ति वस्तु अदादिगणे वर्तते व्यच् तद् तुदादिगणे व्रश्च तुदादिगणधातुः प्रचपि तुदादिगण भ्रश्चपि तुदादिगण अतः केवलम् एकः एव धातुः दिवादिगणे वर्तते अनन्तरं किम् अस्ति शमामष्टानां दीर्घः शनि तदपि अस्माभिः दृष्टमेव किल तत्र शममष्टानाम् अष्टधातवः शमादिगणे सन्ति शममष्टानां किं भवति शनि प्रत्यये परे तेषां दीर्घत्वं भवति दीर्घत्वम् इत्युक्ते शं शां भवति
शो तनुकरणे चो चेदरे अस्माभिः दृष्टवतश्शनीति सूत्रेण उकारस्य लोपः। अनन्तरं शमामष्टानां शनि पश्यतु। शमादि अन्तर्गणे अष्टधातवः सन्ति, तेषां दीर्घत्वं दीर्घः शनि शमु शमो शं प्लस् शन प्लस् तिप् तेन किं रूपं वदतु। हम्म? शाम्यति। शाम्यति। तद्वत् द्वितीय धातु तमु ताम्यति। ताम्यति। एतावदेव। अत्र पश्यतु। शमु शाम्यति, तमु ताम्यति, दमु दाम्यति, श्रमु श्राम्यति, भ्रमु तदपूर्वं दृष्टमेव। भ्राम्यति विकल्पेन शप् अपि भवति, भ्रमति। क्षमु क्षाम्यति, क्लमु तदपि दृष्टं पूर्वं, क्लाम्यति अथवा अन्यरूपम् अस्ति, क्लामति अपि रूपम् अस्ति किल। क्लामति शप् प्रत्ययः अपि विकल्पेन भवति। मदी तत्र मद्धातोः रूपं माद्यति। दीर्घः कुत्र भवति? दीर्घादेशः अचः स्थाने, अचश्च इति परिभाषया अचः स्थाने एव दीर्घादेशः भवति, कृत्वा माद्यति माद्यतः इति। कति धातवः सन्ति? 1 2 एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट। क्षमाम् अष्टानां शनि शन प्रत्यये परे दीर्घादेशः अवगम्यते। यस। That's Yes. it. We'll stop here. Then all Vishesha Dhatus are done. Some more Dhatus are there, which are not Vishesha Dhatus, the sutras for which already we know we have to apply and get the form. Any doubts? No. So do you follow? Huh? All these things, do you do some homework? Please do. Just to keep everything settled in your mind. Don't get confused. I keep repeating so many things again and again because you see many things I repeat so that it will help you to retain. Do you follow Sanskritam? Any difficulty? Yes. Is it okay? Some words I some words I infer from the context. Like what? You tell me which one. I'll explain in English. Okay. No, Hmm. I Now it's I don't okay, have but it. I'm telling. Okay. Should we continue in Sanskritam or English? We can go in So you Sanskrit. stop me where you don't understand and then tell me. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate. Om Shanti Shanti Shanti. Harihi Om Shri Guru Harihi Om. धन्यवाद। Bye.